ॐ सहना भवतो सहनो भुनक्तो सह वेद्यङ्गरवावहै तेजस्विनावधीतमस्त्वमाविद्विषावहै ओम् शान्ति शान्ति शान्तिः भृगर्वैवारुणिः वरुणम् विदरमुपसार अधीः भगवा ब्रह्मेति तस्माहेतत्प्रवाच अन्नम् प्राणम् चक्षस्वा त्रम् वरावाचमिति तम् यतो वायिवानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिशंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपालप्यता सदपस्तप्त्वा अन्यम् ब्रह्मेलिव्यजानात् अन्नाध्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ते अन्नम् प्रयन्त्यभिशंविशन्ति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अभिः भगव ब्रह्मेति तम्भावाच तपसा ब्रह्म विजिज्ञासाव तपो ब्रह्मेति स तपो तप्यताम् स तपस्तप्त्वा प्राणा ब्रह्मेति व्यजानात् प्राणार्थ्येव खल्विवानि बोतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणम् प्रयन्त्यभिशम्विशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपसार अधिभगवा ब्रह्मे दे तजम् भावाय तपसा ब्रह्म विजिज्ञासस्व तप ब्रह्मेति सपारप्यता स तपस्तप्त्वा मनः ब्रह्मे दिव्यजानात् मनसा ह्येव खल्दिवानि भूतानि जायन्ते मनसा जातानि जीवन्ते मनःप्रयञभिषम्विशन्ति ते त्वद्विज्ञाय पुनरेव वरुणम् वितरमुपसार अधिः भगवो ब्रह्मेति ता तपसा ब्रह्म विजिज्ञासस्व तप ब्रह्मेति विज्ञानम् ब्रह्मे दिव्यजालात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानम् प्रयन्त्यभिषंविशन्तीति त्वद्विद्याय पुनरेव वरुणम् पितरवसारे वाच तपसा ब्रह्म विजिज्ञासस्व तप ब्रह्मेति सतपोदप्यता सतपस्तत्वा आनन्दा ब्रह्मे दिव्यजानात् आनन्दाद्येवकल्पिमाणि भूतानि जायन्ते आनन्देन जातानि जीवन्ते आनन्दम् प्रयन्त्यभिषंविशन्ति शैषा भार्गवेवारुणी विद्या परमे व्यामन्प्रतिष्ठिता य एवम् वेदप्रतिष्ठति अन्नवानन्दादो भवति महान् भवति प्रजया वचभि सेना महान् कीर्त्या अन्नम् न तद्रतम् णोवान्नम् शरीरमन्नादम् प्राणे शरीरम् प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ने प्रतिष्ठितम् सयले तदन्नमन्ये प्रतिष्ठितम् वेदः प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया महान् महाङ्कीर्त्या अन्नन्न परिचक्षीत तद्व्रतम् आपोवानन्नम् ज्योतिरन्नादम् अप्सज्योतिः प्रतिष्ठितम् ज्योतिशापः प्रतिष्ठिता तदेतदन्नमन्ने प्रतिष्ठितम् स यदेतदन्नमन्ये प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नारो भवति महान् भवति प्रजया पशुभिर्ब्रह्म ीत्या अन्नम् बहु कुर्वेद तद्रतम् पृथिवे अन्नम् आकाशोन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ने प्रतिष्ठितम् स यतदन्नमन्ने प्रतिष्ठितम् वेद प्रतितिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया वचभिर्ब्रह्म वक्षसेन महान् कीर्त्या न कञ्जनवसतो प्रत्याचक्षीत तद्वतम् तस्माद्यया जयाजविधया वन्दम् प्राप्नुयात् अराध्यस्मान्न विद्याचक्षते एतद्वै मुखतोऽन्नगम् राध्रम् मुखतोऽस्मान्नगम् राध्यते एलद्वै मध्यतोऽन्नगम् राधम् मध्यदास्मान्नगम् राज्यते एलद्वान्नतोऽनगम् राधम् अन्नदास्मान्नगम् राज्यते यलेवम् वेदा क्षेमयरिवाजे योलक्षेमयि प्राणालयोः कर्मेति हस्तयोः गतिरिति बालयोः विमुक्तिरिति वायौ इति मानुषे समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युते यश इति पशुषो ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याशे तत्प्रतिष्ठेत्युपासीता प्रतिष्ठावान् भवति तन्मह यत्युपासीता महान्भवति तन्मरयत्युपासीता आनवान् भवति तन्मर नम्यन्ते नम्यन्तेऽस्मै कामाः तद्ब्रह्मेत्युपासीता ब्रह्मवान्भवति तद्ब्रह्मणः परिमरयत्युपासीता पर्येणम् म्रियन्दे द्विषन्दः स्वपत्नाः पर्येप्रियाभ्याः स यश्चायम् पुरुषे यश्चादित्ये स एकः स य एवंवित् अस्माल्लोकात् प्रेत्या एतमन्नमयमात्मानमुपसङ्क्रम्य एतम् प्राणमयमात्मानमुपसङ्क्रम्य एतम् मनोमयमात्मानमुपसङ्क्रम्य एतम् विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान्ये कामरोऽप्यनुसञ्चरन् एतत्सामगायन्नास्ते हा कृत अग्नि श्लोककृत अहमस्मि प्रथम जारदास्य पूर्वम् देवेभ्यो म्रदर्शना ददालि सहि देव मा अहमन्दमन्न मदन्तमास्मि अहम् विश्वम्भुवनमभ्यभवान् स्ववर्णज्योतिः य एवम् वेद इत्युपनिषत् सह न भवतो सह नो भुनत्तो सह वीर्यङ्गरवावहै तेजस्विनावधे नमस्तु मा विद्विषावहै